अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामादरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मं व्यामोहतस्तदितराणिर्णाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य रणो शरणं प्रपद्ये। श्रियक्कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तचनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणशक्तं भवतु मे। प्रणम्य शिरसाचार्यं स्तदाधिष्ठेन वर्त्मना ब्रह्मसूत्रपदान्तस्तवेदान्तार्थः प्रकाश्यते। अथ ज्योतिरधिकरणं ज्योतिश्चरणाभिधानात् छान्दोग्ये अथ यदतः परो दिवो ज्योतिर्दीप्यते विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इदं वावतत् यदिदमस्मिन्नन्तः पुरुषो ज्योतिः इत्यत्र जगत्कारणत्वाव्याप्तनिरतिशयदीप्तियुक्ततया ज्योतिःशब्दनिर्दिष्टं किं प्रसिद्धा आदित्यादिज्योतिः उत परमेव ब्रह्म इति संशयः। प्रसिद्धज्योतिः इति पूर्वः पक्षः। कुतः इदं वाव तद्यदिदम् अस्मिन्नन्तः पुरुषो ज्योतिः इति कौक्षेयज्योतिषा प्रसिद्धेन ऐक्यावगमात् स्ववाक्ये तदतिरिक्तपरब्रह्म असाधारणलिङ्ग अदर्शनाच्च प्राद्धान्तस्थो प्रसिद्धज्योतिषो अन्यदेव परं ब्रह्म इह निरतिशयदीप्तियुक्तं ज्योतिःशब्दनिर्दिष्टम्। कुतः पादोऽस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि इति पूर्ववाक्ये द्युसम्बन्धितया निर्दिष्टस्यैव चतुष्पदो ब्रह्मणः। अथ यततः परो दिवो ज्योतिः इत्यत्र प्रत्यभिज्ञानात् तच्च परमेव ब्रह्म इति विज्ञातं सर्वेषां भूतानां तस्य पादत्वेन व्यपदेशात्। एवं परं ब्रह्मत्वे निश्चिते कौक्षेयज्योतिषः तदात्मकत्वानुसन्धानं फलाय उपदिश्यते इति ज्ञायते। सूत्रार्थस्थो ज्योतिःशब्दनिर्दिष्टं परं ब्रह्म अस्य ज्योतिषः पूर्ववाक्ये सर्वभूतचरणत्व अभिधानात् सर्वभूतपादत्वञ्च परस्यैव ब्रह्मण उपपद्यते। छन्दोभिधानान्नेति चेन्न तथा चेतोऽर्पणनिगमात् तथा हि दर्शनं गायत्री वा इदं सर्वम् इति गायत्र्याख्यच्छन्दसः प्रकृतत्वात् सर्वभूतपादत्वेन गायत्र्या एव विधानात् न ब्रह्म इति चेत् नैतत्। तथा चेतोऽर्पणनिगमात् गायत्री यथा भवति तथा ब्रह्मणि चेतोऽर्पणोपदेशात् गायत्री सादृश्यं चतुष्पात्वं ब्रह्मणि अनुसन्धेयम् इत्युपदिश्यते। गायत्र्याः सर्वात्मकत्वानुपपत्तेः इत्यर्थः। तथा हि दर्शनं तथा हि अन्यत्रापि छन्दस एव सादृश्यात् छन्दःशब्देन अभिधानं दृश्यते। ते वा एते पञ्चान्ये दश सम्पद्यन्ते इत्यारभ्य सैषा विराडन्नात् इति। भूतादिपादव्यपदेशोपपत्तेश्चैवं भूतपृथिवी शरीरहृदयानि निर्दिश्य सैषा चतुष्पदा इति भूतादीनां पादत्वव्यपदेशाश्च ब्रह्मणि एव उपपद्यत इति ब्रह्मैव गायत्री शब्दनिर्दिष्टम् इति गम्यते। उपदेशभेदान्नेति चेन्नोभयस्मिन्नप्यविरोधात् पादोऽस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि इति पूर्ववाक्योदितं परं ब्रह्मैव अस्तु। तथापि अथ यदतः परो दिवो ज्योतिः इति द्युसम्बन्धमात्रेण नेह तत् प्रत्यभिज्ञायते। तत्र च अत्र च उपदेशप्रकारभेदात् तथा हि दिवि इति द्यौः सप्तम्या निर्दिश्यते इह च दिवः परो ज्योतिः इति पञ्चम्या। ततः न प्रतिसन्धानम् इति चेत् न उभयस्मिन्नपि व्यपदेशे उपरिस्थितिरूपार्थैक्येन प्रतिसम्बन्धानाविरोधात्
यथा वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति ज्योतिरधिकरणम्। श्रीमते रामानुजाय नमः।